अस्माकं भारतदेशस्य प्रधानमंत्री महोदय नरेंद्र मोदी महोदयः अहं भवन्तं नमो नमः करोमि। भवान् अस्माकं भारतदेशं जागतिकस्तरे बहु उत्कृष्टः सिद्धं कृतवान्। अतः भवतः मनपूर्वकम् अभिनन्दनं करोमि। अस्माकं महाराष्ट्रराज्ये सर्वे लोकप्रतिनिधि महोदयाः अधुना असंवैधानिक कार्यं कुर्वन्ति। अतः भवान् महाराष्ट्रराज्ये सम्यक्तया ध्यानं दत्वा अतिमहत्त्वपूर्णः प्रश्नः वर्तते, आवश्यकता अपि वर्तते तस्य मराठा आरक्षणस्य। एतस्मात् कारणात् भवान् ध्यानं दत्वा सम्यक्तया निर्णयं स्वीकरोतु। अहं बहवः जनाः सर्वे सुशिक्षिताः जनाः भवन्तम् अतीव मन्यन्ते। पुनश्च एकवारम् अग्रिमे वर्षे पंतप्रधानं पदे द्रष्टुम् इच्छन्ति, परन्तु यदि मराठा आरक्षणं सगे सोयरे इति नियमस्य पालनं तथा च आदेशं न भविष्यति तर्हि बहु काठिन्यं भविष्यति। इतः परम् अस्माकं महाराष्ट्रराज्ये एते लोकप्रतिनिधिजनाः वर्तन्ते, तेषां तु अधुना किमपि भविष्यं न वर्तते। अतः अहं विनन्तिं करोमि, शीघ्रतया भवान् महाराष्ट्रराज्ये मराठा आरक्षणस्य आदेशं ददातु इति विनन्तिं करोमि पुनः पुनः भवन्तम्। अहम् अपेक्षां करोमि भवान् एतद् वीडियो दृष्ट्वा शीघ्रतया भवान् आदेशं दास्यति। अनन्तरम् अस्माकं महाराष्ट्रराज्ये एकः उपमुख्यमन्त्री महोदय वर्तते, तस्य नाम तु अहं न स्वीकरोमि, परन्तु तेन कार्येन बीजेपी इति पक्षस्य अधुना बहु नाम दूषितः अभवत्। तस्य कृते अपि किमपि कार्यं करोतु, नो चेत् लोकसभा विधानसभा आगामी निवडणुकामध्ये सर्वे जनाः किं कुर्वन्ति, किं करिष्यन्ति इति अहमपि न जानामि। तस्य कल्पनामपि कर्तुं न शक्यते। धन्यवादः तर्हि नरेंद्र मोदी महोदयः। धन्यवादः।